CIET NCERT द्वारा प्रस्तुतमस्ति सप्तम कक्षायाः संस्कृतध्वनि पाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 1। प्रथमः पाठः वन्दे भारत मातरम्। भवतां दक्षिणहस्ते एकं QR कोड् अस्ति। तत्र भवन्तः पाठसम्बद्धान् अन्यान् अतिरिक्तसन्दर्भान् प्राप्स्यन्ति। एकं चित्रमस्ति। चित्रे एकः बालकः एका बालिका च स्वमात्रा सह परस्परं संवादं कुरुतः। बालकः वदति, अम्ब, वयं विभिन्नेषु कार्यक्रमेषु आकाशवाण्यां शालायां च वन्दे मातरम् इति गीतं बहुत्र शृणुमः, किन्तु अस्य अर्थं न जानीमः। मातः, अस्य कः अर्थः? बालिका वदति, इदं गीतं कः लिखितवान् इत्यपि मम जिज्ञासा अस्ति। माता वदति, वत्सौ, महान् देशभक्तः बङ्किमचन्द्रः चट्टोपाध्यायः 82-उत्तर-1800 वर्षे आनन्दमठः इति नामकम् उपन्यासं लिखितवान्। वन्दे मातरम् इति गीतं तस्मिन् एव उपन्यासे वर्तते। वन्दे मातरम् इत्यस्य अर्थः अस्ति यत् अहं मातुः वन्दनं करोमि इति। मातः, इदं गीतं कस्यां भाषायाम् अस्ति इति बालिका वदति। बालकः अपि वदति, मातः, अस्मिन् गीते वर्ण्यः विषयः कः अस्ति? माता उत्तरति, पुत्री, एतद् गीतं संस्कृतं बाङ्ग्ला च इति भाषाद्वये वर्तते। पुत्र, अस्मिन् गीते भारतमातुः स्वरूपस्य रम्यं वर्णनम् अस्ति। पृष्ठसङ्ख्या 2। अत्र एकं चित्रमस्ति। भारतस्य मानचित्रं वर्णितमस्ति। भारतस्य प्राचीनानि तीर्थक्षेत्राणि, नगराणि, पवित्राः नद्यः, श्रेष्ठाः पर्वतमालाः च मानचित्रे सन्ति। एतेषां तीर्थक्षेत्राणां, नदीनां, पर्वतमालानां, नगराणां च नामानि इदानीं जानीमः। 1. अयोध्या, 2. मथुरा, 3. हरिद्वारं, 4. काशी, 5. कांची, 6. अवंतिका, 7. वैशाली, 8. द्वारिका, 9. पुरी, 10. गया, 11. प्रयागराजः, 12. पाटलिपुत्रं, 13. विजयनगरं, 14. इंद्रप्रस्थं, 15. सोमनाथः, 16. अमृतसरः, 17. अमरनाथः, 18. लामायुरुः, 19. वैष्णवदेवी, 20. ज्वालामुखी, 21. केदारनाथः, 22. बद्रीनाथः, 23. ज्योतिर्मठः, 24. कुरुक्षेत्रं, 25. सम्मेतशिखरं, 26. वैद्यनाथः, 27. नवद्वीपः, 28. कामाख्या, 29. तवाङ्गः, 30. परशुरामकुण्डं, 31. सनामहिः, 32. त्रिपुरसुन्दरी, 33. भोरमदेवः, 34. भद्राचलं, 35. श्रीशैलम, 36. तिरुपतिः, 37. तिरुवन्नामलयः, 38. श्रीरंगम, 39. रामेश्वरम, 40. कन्याकुमारी, 41. शबरीमलयः, 42. शृंगेरी, 43. रजतपीठपुरम, 44. गोमन्तकं, 45. कूडलसङ्गमः, 46. पाण्डुरङ्गपुरं, 47. भीमशङ्करः, 48. त्र्यम्बकेश्वरम, 49.
घुष्मेश्वरम 50, ओंकारेश्वरम 51, पदलिप्तपुरम 52, नागेश्वरम 53, अर्बुदगिरिः 54, अजयमेरुः। पृष्ठसङ्ख्या 3। अत्र द्वे चित्रे स्तः। एकस्मिन् चित्रे बालकौ मात्रा सह वार्तालापं कुरुतः। बालकः पृच्छति, अम्ब, एतस्य गीतस्य किं वैशिष्ट्यं? माता वदति, बालौ, स्वतन्त्रतायाः आन्दोलने सर्वे देशभक्ताः एतत् गीतं मन्त्रम् इव गायन्ति स्म। सम्प्रति अपि इदं गीतं श्रुत्वा गीत्वा च वयं सर्वे भारतीयाः प्रेरिताः भवामः। तर्हि अपरस्मिन् चित्रे बालिका वदति, मातः, वन्दे मातरम् इति गीतस्य अर्थः इतिहासः च कियान् महान् अस्ति खलु? बालकः पृच्छति, अम्ब, आवाम् अस्माकं राष्ट्रध्वजस्य विषये अपि किञ्चित् ज्ञातुम् इच्छावः। माता वदति, साधु, अधुना वयं भारतमातुः त्रिवर्णध्वजस्य च विषये जानीमः। एषा अस्माकं वत्सला भारतमाता। अहो, अस्माकं भारतमातुः महात्म्यं साक्षात् पर्वतराजः हिमालयः मुकुटरूपेण अस्याः मस्तके शोभते। अस्याः चरणौ प्रक्षालयति स्वयं रत्नाकरः समुद्रः। भारतभूमौ महेन्द्रः, मलयः, सह्यः, रैवतकः, सिन्ध्यः, अरावलिः इत्यादयः श्रेष्ठाः पर्वताः विराजन्ते। अत्रैव गङ्गा, यमुना, सरस्वती, सिन्धु, ब्रह्मपुत्रः, गण्डकी, महानदी, नर्मदा, गोदावरी, कृष्णा, कावेरी इत्यादयः पवित्राः नद्यः प्रवहन्ति। नद्यः अपि अस्माकं मातरः इव। अयोध्या, मथुरा, हरिद्वारं, काशी, काञ्ची, अवन्तिका, वैशाली, द्वारिका, पुरी, गया, प्रयागः, पाटलिपुत्रं, विजयनगरम्, इन्द्रप्रस्थं, सोमनाथः, अमृतसरः इत्यादीनि मङ्गलानि तीर्थक्षेत्राणि नगराणि च भारतभूमौ एव सुशोभन्ते। एतेषां तीर्थक्षेत्राणां धूलिं ललाटे स्थापयितुं विविधेभ्यः प्रदेशेभ्यः असङ्ख्याः जनाः आगच्छन्ति। पृष्ठसङ्ख्या 4। अत्र एकं चित्रमस्ति। चित्रे हिमालयस्य शिखरे शूराः सैनिकाः श्वेतवर्णकेषु शीतरक्षकवस्त्रेषु जैकेट् इति धारयन्ति। एकस्य नेतुः हस्ते भारतीयः त्रिवर्णः ध्वजः अस्ति। अन्ये च सैनिकाः वामतः दक्षिणतः च पङ्क्तौ सन्ति। तेषां हस्ते भुशुण्डिकाः सन्ति। भारतमातुः हस्ते विलसति त्रिवर्णयुतः राष्ट्रध्वजः। अहो, अस्य शोभा! अस्मिन् राष्ट्रध्वजे केशरः, श्वेतः, हरितः च वर्णाः विराजन्ते। ध्वजस्य मध्ये सुन्दरं नीलवर्णं चक्रमपि शोभते। ध्वजे विराजमानाः वर्णाः चक्रं च विशिष्टं सन्देशं प्रयच्छन्ति। अपरस्मिन् चित्रे केचन सैनिकाः हिमालयस्य शिखरे सन्ति। तेषां हस्ते त्रिवर्णः ध्वजः अस्ति। त्रिवर्णध्वजस्य ऊर्ध्वभागे विराजते केशरवर्णः। एषः वर्णः त्यागपरम्परायाः, शौर्यपरम्परायाः च सूचकः अस्ति। ये भारतमातुः आजीवनं सेवां कृतवन्तः, देशस्य स्वतन्त्रतां प्राप्तुं सहर्षं स्वप्राणान् अर्पितवन्तः च, तेषां वीराणां बलिदानं सूचयति एषः वर्णः। जयतु सैनिकः इति वक्तुम् अस्मान् प्रेरयति ध्वजस्थितः अयं केशरवर्णः। पृष्ठसङ्ख्या 5। अत्र एकं चित्रमस्ति। चित्रे
एकत्र गृहस्य चित्रमस्ति, लघुशशकमस्ति, एकः कृषकः क्षेत्रे कार्यं करोति। कृषकबान्धवाः अस्माकं भारतभूमिं सर्वदा स्वस्वेदबिन्दुभिः सिञ्चन्ति। एतेषां परिश्रमेण एव भारतभूमिः हरितवर्णमयी, समृद्धा, सस्यश्यामला च सञ्जाता। भारतमातुः समृद्धेः एषा आभा हरितवर्णरूपेण अस्माकं राष्ट्रध्वजे विराजते। जयतु कृषकः इति वक्तुम् अस्मान् प्रेरयति ध्वजस्थितः एषः हरितवर्णः। पृष्ठसङ्ख्या 6। अत्र एकं चित्रमस्ति। चित्रे एकः वैज्ञानिकः विज्ञानशालायां किमपि परीक्षते। अपरत्र राकेट्, वायुयानं, नौका इत्यादीनां चित्राणि अपि सन्ति। मध्ये स्थितः श्वेतवर्णः शान्तेः, सत्यस्य च द्योतकः अस्ति। अणुशास्त्रे, संगणकशास्त्रे, चिकित्साशास्त्रे, अन्तरिक्षशास्त्रे, आयुधशास्त्रे इत्यादिषु विज्ञानस्य विभिन्नेषु क्षेत्रेषु भारतीयैः वैज्ञानिकैः महत् यशः प्राप्तमस्ति। वैज्ञानिकानां तत् धवलं यशः धवलवर्णरूपेण राष्ट्रध्वजस्य मध्ये विलसति। भारतीयं विज्ञानं शान्तिं, प्रगतिं, सुरक्षां च परिपोषयति। जयतु वैज्ञानिकः इति वक्तुम् अस्मान् प्रेरयति ध्वजमध्यस्थः अयं धवलवर्णः। अत्र चित्रे एकं वन्दे भारत रेलयानम् अस्ति। पृष्ठसङ्ख्या 7। अत्र एकं चित्रमस्ति, नीलचक्रमस्ति। ध्वजमध्ये यत् नीलचक्रमस्ति अत्र स्थापितमस्ति। ध्वजे विराजमानस्य घननीलवर्णस्य चक्रस्य नाम धर्मचक्रम् इति। अस्मिन् चक्रे 24 अराः सन्ति। एतत् चक्रं चलनीयं कर्तव्यपथे वै न विरम सततं चल इति भावं बोधयति। सूर्यः विरामं विना नित्यं सञ्चरति। नदी कष्टानि सहमाना अपि ध्येयं प्रति नित्यं प्रवहति। इदं चक्रं जीवने श्रान्तेः, आलसस्य, प्रमादस्य च स्थानं न भवतु इति सन्देशं प्रयच्छति। वयं सर्वे अपि धन्याः यत् अस्यां पवित्रभूम्यां जन्म प्राप्तवन्तः। वयं पवित्रायाः भारतमातुः नित्यं वन्दनं कुर्मः। अस्याः गौरववर्धनार्थं च प्रयत्नं कुर्मः। आगच्छन्तु, मिलित्वा सर्वे गायामः। वयं बालका भारतभक्तः, वयं बालिका भारतभक्तः, वयं हि सर्वे भारतभक्तः, पृथ्वीं स्वर्गं जेतुं शक्तः। चित्रे गीतं गायमानाः केचन बालकाः सन्ति। एकस्य बालकस्य हस्ते ध्वजः अस्ति। लघुबालकस्य हस्ते अपि त्रिवर्णः ध्वजः अस्ति। बालिकायाः हस्ते पतङ्गः अस्ति। पृष्ठसङ्ख्या 8। वयं शब्दार्थान् जानीमः। शब्दः, अर्थः हिन्दी, इंग्लिश मातृभाषया अर्थं लिखन्तु। वन्दे, प्रणामं करोमि, प्रणाम करता हूँ, करती हूँ। आई ग्रेट, आलिङ्ग्यः, आलिङ्गनं कृत्वा, आलिङ्गन करके। हैविंग, एम्ब्रेस्ड, बहुत्र, बहुषु स्थानेषु, अनेक स्थानों पर। इन मैनी प्लेसेस। शृणुमः, श्रवणं कुर्मः, हम सुनते हैं। वी लिसन, जिज्ञासा, ज्ञातुम इच्छा, जानने की इच्छा, क्यूरियोसिटी। उपन्यासम, बृहत् कथा रूपम, उपन्यास को, नोवेल। रम्यम, सुंदरम, रमणीय, प्लेजेंट। आंदोलने, क्रांतौ, आंदोलन में, इन द मूवमेंट। वत्सला, स्नेहयुक्ता, स्नेहमयी, लविंग। महात्म्यम, महत्वम, महिमा, ग्रेटनेस। मुकुट रूपेण,
किरीट रूपेण, मुकुट रूप से, एज अ क्राउन। पर्वत राजः, पर्वतानां राजा, पर्वतों का राजा, द किंग ऑफ माउंटेन्स। रत्नाकरः, समुद्रः, सागर, सी अथवा ओशियन। तीर्थक्षेत्राणि, पुण्यक्षेत्राणि, तीर्थस्थल, होली प्लेसेस। धूलिम, क्षितिकणम, धूल को, डस्ट। ललाटे, भाले, माथे पर, ऑन द फोरहेड। विराजमानः, शोभायमानः, सुशोभित होता हुआ, शाइनिंग। सूचकः, बोधकः, सूचित करने वाला, इंडिकेटर। केशर वर्णः, केसर वर्णः, केसरिया रंग, सैफ्रॉन कलर। प्राप्तुम, लब्धुम, पाने के लिए, टू गेट। वक्तुम, भाषितुम, बोलने के लिए, टू स्पीक। कृषक बांधवाः, कृषिवल बांधवाः, किसान भाई। आर डेयर फार्मर्स। स्वेद बिंदुभिः, घर्मस्य जलकणैः, पसीने की बूंद। बाय स्वेट ड्रॉप्स। सिंचन्ति, सिंचनम कुर्वन्ति, सींचते हैं, स्प्रिंकल। पृष्ठ संख्या 9। पृष्ठ संख्या 9। शस्य श्यामला, शस्य ही घनश्यामा, उपजों से हरी भरी। डेंसली कवर्ड विद फ्लोरा। आभा, कांति, चमक, लश्चर। अणुशास्त्रे, परमाणु शास्त्रे, परमाणु विज्ञान में। इन एटॉमिक साइंस, आयुध शास्त्रे, रिपीट, शस्त्र विज्ञाने, शस्त्र विज्ञान में। इन साइंस ऑफ वेपन्स। धवलम, शुक्लम, श्वेत, वाइट। घन नील वर्णस्य, गाढ़ नील वर्णस्य, गहरे नीले रंग का, ऑफ नेवी ब्लू कलर। अराह, चक्रस्य यष्टिकाः, तीलियां, स्पोक्स ऑफ अ व्हील। कर्तव्य पथे, कर्तव्यस्य मार्गे, कर्तव्य मार्ग पर, ऑन द पाथ ऑफ ड्यूटी। सहमाना, सहनम कुर्वती, सहती हुई, बेयरिंग। श्रांतेः, क्लांतेः, थकान का, ऑफ टायर्डनेस। प्रमादस्य, अनवधानतायाः, असावधानता का, ऑफ केयरलेसनेस। जेतुम, विजयम प्राप्तुम, जीतने के लिए, टू विन। मातृभाषाया अर्थं लिखन्तु इत्यत्र रिक्तस्थानम् अस्ति। भवन्तः स्वमातृभाषया शब्दानाम् अर्थम् अत्र लिखन्तु। प्राचीन भौगोलिक नाम्नाम् आधुनिक नामानि नामान्तराणि च इति कृत्वा एका तालिका अत्र वर्तते। प्राचीनानि तीर्थक्षेत्राणि, नगराणि च। हरिद्वारम, माया अथवा मायापुरी। विजयनगरम, हम्पे। घुष्मेश्वरम, घृष्णेश्वरम। रजतपीठपुरम, उडुपी अथवा ओडुप। काशी, वाराणसी। पाटलिपुत्रम, पटना। गोमंतकम, गोवा। अवंतिका, उज्जैनः। पांडुरंगपुरम, पंढरपुरम। अर्बुदगिरिः, आबू पर्वतः अथवा दिलवाड़ा। इंद्रप्रस्थम, देहली अथवा दिल्ली। अजयमेरुः, अजमेरः, पुष्करम च। पदलिप्तपुरम, पालिताना अथवा पुंडरीकगिरिः अथवा शत्रुंजय गिरिराजः। अत्र पवित्राः नद्यः वर्णयन्ते। यमुना, कालिंदी, सरयुः, घाघरा, शतद्रुः, शतद्रुः, सतलुज, शोणा, सोन। परुष्णी, रावी। चर्मणवती, चंबल, रेवा, नर्मदा, गोदा, गोदावरी। तापी, ताप्ती, वेत्रावती, बेतवा, वितस्ता,
झेलम, कौशिकी, कोसी, गंगा, जाह्नवी, भागीरथी अथवा अलकनंदा, शारदा, काली अथवा महाकाली, गंडकी, नारायणी अथवा सदानीरा, चंद्रभागा, असिक्नी अथवा चिनाब। श्रेष्ठाः पर्वतमालाः वर्णयन्ते। महेन्द्रगिरिः, पूर्वीघाटः पर्वतमाला, रैवतकः, गिरनारः पर्वतमाला, सह्याद्रिः, पश्चिमीघाटः पर्वतमाला उपरिभागः, अरावलिः, अरावली पर्वतमाला, विन्ध्याचलः, विन्ध्यः पर्वतमाला, मलयाचलः, पश्चिमीघाटः पर्वतमाला अधभागः। पृष्ठ संख्या 10। वयम् अभ्यासं कुर्मः। प्रश्न संख्या 1। अधः प्रदत्तानां प्रश्नानाम् एकपदेन पदद्वयेन वा उत्तरं लिखन्तु। क पर्वतराजः कः? अग्रे रिक्तस्थानमस्ति। ख समुद्रः कस्याः चरणौ प्रक्षालयति? अग्रे रिक्तस्थानं। ग त्रिवर्णयुतः ध्वजः कुत्र विलसति? अग्रे रिक्तस्थानं। घ ध्वजस्थितः केशरवर्णः अस्मान् किं वक्तुं प्रेरयति? रिक्तस्थानं। ङ कृषकबान्धवाः भारतभूमिं कैः सिञ्चन्ति? अग्रे रिक्तस्थानं। च केषां धवलं यशः राष्ट्रध्वजस्य मध्ये विलसति? रिक्तस्थानं। छ सूर्यः कं विना नित्यं सञ्चरति? अग्रे रिक्तस्थानं। रिक्तस्थानेषु उत्तराणि लिखित्वा पूरयन्तु। प्रश्नसंख्या 2। अधः प्रदत्तानां प्रश्नानां पूर्णवाक्येन उत्तरं लिखन्तु। क पवित्राः नद्यः काः? अधोभागे रिक्तस्थानमस्ति। ख विविधेभ्यः प्रदेशेभ्यः जनाः किमर्थम् आगच्छन्ति? अधोभागे रिक्तस्थानं। ग धर्मचक्रं कं भावं बोधयति? रिक्तस्थानं। घ कृषकबान्धवानां परिश्रमेण भारतभूमिः कथं सञ्जाता? अधोभागे रिक्तस्थानं। ङ विज्ञानस्य केषु क्षेत्रेषु भारतीयैः यशः प्राप्तम्? अधोभागे रिक्तस्थानं। च अन्ते सर्वे किं गीतं गायन्ति? अधोभागे रिक्तस्थानं। रिक्तस्थानेषु उत्तराणि पूरयन्तु। पृष्ठसंख्या 11। प्रश्नसंख्या 3। रेखाङ्कितानि पदानि आश्रित्य उदाहरणानुसारं प्रश्ननिर्माणं कुर्वन्तु। यथा अस्माकं वत्सला भारतमाता। अग्रे रिक्तस्थानमस्ति। उदाहरणं प्रदत्तमस्ति। केषां वत्सला भारतमाता इति विधिना आत्मना कुर्वन्तु। क समुद्रः भारतमातुः इति रेखाङ्कितं पदं चरणौ प्रक्षालयति। अग्रे रिक्तस्थानं। ख जनाः तीर्थक्षेत्राणां धूलिं ललाटे इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानमस्ति। ग वीराः भारतमातुः सर्वदा सेवां कृतवन्तः। अत्र वीराः इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानमस्ति। घ जयतु कृषकः इति वक्तुम् अस्मान् प्रेरयति। अस्मान् इति पदं रेखाङ्कितमस्ति। अग्रे रिक्तस्थानमस्ति। ङ नदी कष्टानि सहमाना प्रवहति। नदी इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानं। च वयं गौरववर्धनार्थं प्रयत्नं कुर्मः। प्रयत्नम् इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानमस्ति। रिक्तस्थानेषु रेखाङ्कितपदानि आधृत्य प्रश्नान् लिखन्तु। प्रश्नसंख्या 4। अधः प्रदत्तानां शब्दानाम् उदाहरणानुसारं रिक्तस्थानेषु रूपाणि लिखन्तु। एकवचनं, द्विवचनं, बहुवचनं। क यथा चरणं, चरणौ। अग्रे रिक्तस्थानं ब्रैकेट् मध्ये द्वितीया विभक्तिः। ख नदी रिक्तस्थानं नद्यः प्रथमा विभक्तिः। ग ललाटे रिक्तस्थानं सप्तमी विभक्तिः। घ देशाय रिक्तस्थानं चतुर्थी विभक्तिः। ङ चक्रं रिक्तस्थानं चक्राणि प्रथमा विभक्तिः। च रिक्तस्थानं
रिक्तस्थानं वैज्ञानिकः तृतीया विभक्तिः। 6 अहं रिक्तस्थानं प्रथमा विभक्तिः। ज विज्ञानस्य रिक्तस्थानं षष्ठी विभक्तिः। अत्र रिक्तस्थानेषु उचितपदान् लिखन्तु। प्रश्नसङ्ख्या 5 अधः प्रदत्तानि वाक्यानि पठित्वा मातृभाषायाम् अथवा प्रान्तीयभाषायाम् अथवा आङ्ग्लभाषायां वा अनुवादं कुर्वन्तु। क भारतभूमौ पवित्राः नद्यः प्रवहन्ति। अग्रे रिक्तस्थानमस्ति। ख भारतस्य मस्तके हिमालयः मुकुटरूपेण शोभते। पृष्ठसङ्ख्या 12 ग भारतभूमौ श्रेष्ठाः पर्वताः विराजन्ते। रिक्तस्थानं घ राष्ट्रध्वजे केशरः श्वेतः हरितः च वर्णाः सन्ति। रिक्तस्थानं ङ वयं भारते जन्म प्राप्तवन्तः। रिक्तस्थानेषु अनुवादं लिखन्तु। प्रश्नसङ्ख्या 6 अधः प्रदत्तानां शब्दानाम् उदाहरणानुसारं विभक्तिं वचनं च लिखन्तु। शब्दः विभक्तिः वचनम्। उदाहरणं प्रदत्तमस्ति। क भारतमाता विभक्तिः प्रथमा विभक्तिः वचनम् एकवचनम्। इत्थं प्रकारेण अग्रे आत्मना कुर्वन्तु। ख नद्यः रिक्तस्थानं ग ललाटे रिक्तस्थानं घ तीर्थक्षेत्राणां रिक्तस्थानं ङ देशस्य रिक्तस्थानं च बलिदानं रिक्तस्थानं छ कृषिवलबान्धवाः रिक्तस्थानं ज अस्मान् रिक्तस्थानं झ क्षेत्रेषु रिक्तस्थानेषु उत्तराणि लिखन्तु। प्रश्नसङ्ख्या 7 पाठे प्रयुक्तानि क्रियापदानि रिक्तस्थानेषु लिखन्तु। यथा शृणुमः रिक्तस्थानं अग्रे चतुर्षु पंक्तिषु रिक्तस्थानानि सन्ति। अत्र क्रियापदानि लेखितव्यानि सन्ति। पृष्ठसङ्ख्या 13 प्रश्नसङ्ख्या 8 अधः प्रदत्तानां क्रियापदानां त्रिषु पुरुषेषु त्रिषु वचनेषु च लट्लकारस्य रूपाणि लिखन्तु। एकवचनं द्विवचनं बहुवचनं प्रथमपुरुषः। यथा भवति एकवचनं भवति अग्रे रिक्तस्थानं मध्यमपुरुषः रिक्तस्थानं उत्तमपुरुषः रिक्तस्थानं अग्रे एकवचनं द्विवचनं बहुवचनं प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः। प्रथमपुरुषे एकवचने अस्ति। अग्रे रिक्तस्थानं मध्यमपुरुषे अपि रिक्तस्थानं उत्तमपुरुषे अपि रिक्तस्थानं। इत्थमेव अग्रे तालिकाद्वयं वर्तते। एकवचनं द्विवचनं बहुवचनं प्रथमपुरुषः रिक्तस्थानं मध्यमपुरुषः रिक्तस्थानं उत्तमपुरुषः रिक्तस्थानं इच्छामः। अग्रे एकवचनं द्विवचनं बहुवचनं प्रथमपुरुषः रिक्तस्थानम् आगच्छन्ति मध्यमपुरुषः रिक्तस्थानं उत्तमपुरुषः रिक्तस्थानं। प्रथमतालिकायां भूधातोः रूपाणि सन्ति। द्वितीयतालिकायाम् अस् धातोः रूपाणि सन्ति। तृतीयतालिकायाम् इच्छ धातोः रूपाणि सन्ति। चतुर्थतालिकायां च आगच्छ धातोः रूपाणि लेखनीयानि सन्ति। पृष्ठसङ्ख्या 14 योग्यताविस्तरः कार्यम् 1 भारतस्य राष्ट्रगानस्य वन्दे मातरम् इत्यस्य पूर्णं मूलस्वरूपं मिलित्वा गायामः। वन्दे मातरं मूलगीतं वन्दे मातरं सुजलां सुफलां मलयज शीतलां शस्य श्यामलां मातरं
वन्दे मातरम् वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनीं फुल्लकुसुमितद्रुमदलशोभिनीं सुहासिनीं सुमधुरभाषिणीं सुखदां वरदां मातरं वन्दे मातरम् वन्दे मातरम्। कोटिकोटिकण्ठकलकलनिनादकराले द्विसप्तकोटिभुजै धृतखरकरवाले के बोले माँ तुमि अबले बहुबलधारिणीं नमामि तारिणीं रिपुदलवारिणीं मातरं वन्दे मातरं वन्दे मातरम्। तुमि विद्या तुमि धर्म तुमि हृदि तुमि मर्म त्वं हि प्राणः शरीरे बाहुते तुमि मा शक्ति हृदये तुमि मा भक्ति तुम्हारी प्रतिमा गढ़ी मंदिरे मंदिरे वन्दे मातरम् वन्दे मातरम्। त्वं हि दुर्गा दशप्रहरणधारिणी कमला कमलदलविहारिणी वाणी विद्यादायिनी नमामि त्वां नमामि कमलाम् अमलाम् अतुलां सुजलां सुफलां मातरं वन्दे मातरम्। श्यामलां सरलां सुस्मितां भूषितां धरणीं भरणीं मातरं वन्दे मातरं वन्दे मातरम्। कार्यसंख्या 2। ब्रिटिश् जनानां शासनकाले प्रमुखकार्यक्रमेषु तेषां राष्ट्रगीतं गॉड सेव द क्वीन् इति सर्वे अनिवार्यरूपेण गायन्ति स्म। तद् ज्ञात्वा बङ्किमचन्द्रवर्यः तस्य गीतस्य विकल्परूपेण भारतमातुः गौरवसूचकं वन्दे मातरम् इति गीतं रचितवान्। एतद् गीतं 1982 वर्षे प्रकाशिते आनन्दमठ इति ग्रन्थे वर्तते। तस्य प्रकाशनात् पूर्वमेव भारतीयाः वन्दे मातरं गीतं सर्वत्र गातुम् आरब्धवन्तः। वन्दे मातरम् इति गीतेन सह एतस्य इतिहासः अपि अवश्यं सर्वैः पठनीयः। परियोजनाकार्यम् 1। जयतु सैनिकः जयतु कृषकः जयतु वैज्ञानिकः इति उद्घोषान् बृहत् फलके विलिख्य विद्यालयस्य कक्षायाः च भित्तिषु स्थापयन्तु। एतेषां मातृभाषया अनुवादं च कुर्वन्तु। 2। स्वप्रदेशे विद्यमानानां नदीनां पर्वतानां तीर्थक्षेत्राणां च नामानि लिखन्तु। 3. विरामदिनेषु मातापितृभ्यां सह कृषिक्षेत्रं गच्छन्तु। तत्र कृषिकार्यं दृष्ट्वा संस्कृतभाषया पञ्चवाक्यैः अस्य वर्णनं कुर्वन्तु अथवा चित्रं रचयन्तु। 4. दशानां देशभक्तानां नामसहितानि चित्राणि सङ्कलय्य A3 आकारस्य कलापत्रके A3 साइज़् ड्रायिङ्ग् शीट् संश्लेषयन्तु। इति प्रथमः पाठः समाप्तः।
सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं ध्वन्याङ्कनं वीरेन्द्र रावत वाचनस्वरः डॉक्टर चंचल झा निर्माण सहयोगिनः कुसुमलता निर्देशनं निर्माणं च विमलेश चौधरी प्रस्तुतिः च CIET NCERT नवदेहली भारतम्।